अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। धर्मात्मजं धर्मभुवं धर्मज्ञं धर्मकोविदं चष्मा दो धर्मारिध्वान् ततरणिं श्रीकृष्णं प्रणमाम्यहम्। वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैरुक्ता धर्मनन्दनमहं विचिन्तये। रिकॉर्डिंग शुरू है ना आपका गुरु? मेरा नहीं है, आप में ही रिकॉर्डिंग होगा। ओके आप बाद में लिंक भेजेंगे। ओके। ब्रह्मसूत्र भाष्य रत्ने तृतीयाध्यायस्य तृतीये पादे अष्टाविंशम् अधिकरणम्। एक आत्मनः शरीरे भावात् व्यतिरेकस्तद्भावभावित्वान् न तूपलब्धिवत् इति सूत्रद्वयात्मकम् इदम् अधिकरणम्। अत्र अस्य अधिकरणस्य आदौ पारायणम्। इह तु पूर्वोक्त ब्रह्मस्वरूपानुसन्धानं जीवस्य एकात्मतया सर्वासु परविद्यासु युज्यते पृथक्तया वा इति संशयः। तत्रैके मन्यन्ते शरीरे भावात् वर्तमानत्वात् उपासितुः आत्मनः कर्तृत्वभोक्तृत्वापत्तिः अवगम्यते। तदात्मतया अवस्थितस्य परमात्मनस्तु कर्तृत्वभोक्तृत्वादि लक्षणरूप अनुसन्धानं च युज्यते। अतः जीवस्य कर्तृत्वादि परिहाराय सर्वासु परविद्यासु एकात्मतया परब्रह्मानुसन्धानम् इति प्राप्ते सिद्धान्तः उच्यते। व्यतिरेकस्तद्भावभावित्वान् न तु उपलब्धिवत् नैवम् यत्कर्तृरूप अन्नस्य उपासितुः एकात्मतया यत्कर्तुः यत्कर्तृरूपान्नस्य उपासितुः एकात्मतया परमात्मा अनुसन्धेयः। किन्तु कर्तृत्वादि परिहाणायापि उपास्यतया भिन्नः एव अनुसन्धेयः। किञ्च सांसारिक स्वभावात् मुक्तेः अपहरपापत्वादिप्राप्त्यर्हे शुद्ध निजात्मनि तु यो व्यतिरेकः ततः पृथक्तया स्थितः अपहरपापत्वादि परमात्मगुणकलापः यो अनुसन्धेयः कुतः यो अनुसन्धेयः कुतः तद्भावभावित्वात् तद्भावभावित्वात् परमात्मपारुषत्वोपलब्ध्या परमात्मभावभावित्वात् न तु उपलब्धिवत्। यथा जीवात्मनः कृष्णोपासनेन स्वविषया स्वस्वरूपोपलब्धिः तथा अपहरपाप्मत्वादिगुणोपलब्धिः परमात्मोपासनेन स्वविषया न भवति, किन्तु तदुपासनेनैव परमात्मविषया तद्गुणलब्धिः स्यात्। ननु जीवस्य परमात्मोपासनेन अपहरपाप्मत्वाद्यदृष्टगुणोपलब्धिकथने विजर विमृत्युत्वयोः वस्तुतया जीवस्वरूपे विद्यमानत्वात् कथं पुनः परमात्मतः तत्प्रादुर्भावः उक्तः इति चेत् तत्रोत्तरम्। अनाद्यविद्या सम्बन्धबलेन जीवस्य अनादिजन्म मरणादिजन्म
मरणादि प्रवाह प्राप्तौ जरा मरणादि धर्मोपलब्धेः नित्य विद्यमानत्वात् वस्तुतस्तु तौ परमात्मधर्मावेव भवतो न तु जीवधर्मौ अतः न तत्र शंकावकाशः इति। अतः उपासकेन सर्वपरविद्यासु अपहरपापत्वादिगुणानुसन्धानेन सर्वात्मा परमात्मा अनुसन्धेयः। एक एव आत्मनः शरीरे भावात् इति पूर्वपक्षसूत्रम् व्यतिरेकस्तद्भावभावित्वात् न तु उपलब्धिवत् इति च सिद्धान्तसूत्रम्। पूर्वेषु अधिकरणेषु सर्वत्रापि ब्रह्म उपास्यम्, जीवः अयमात्मा उपासकः। उपासकोऽयं जीवः परमपुरुषस्य स्वरूप अनुसंधानं करोति, परब्रह्मानुसंधानं करोति। एतत्तु स्पष्टम्। अतः ब्रह्मस्वरूपानुसंधानम् इह प्रोक्तम्। तदानीम् एषः ब्रह्मस्वरूपानुसंधानं कथं करोति? स्वां स्वस्मिन् आत्मत्वेन रूपेण करोति अथवा स्वात्मकतया एव करोति। परमात्मा तो अनुसन्धेयः, तदीयं स्वरूपम् अनुसन्धेयं। तत्स्वरूपं स्वस्य स्वात्मकतया अनुसन्धानं करोति, एकात्मतया अनुसन्धानं करोति, अथवा स्वापेक्षया भिन्नः अयम् आत्मा स्वस्मिन् विराजते इत्येवं रूपेण अनुसन्धानं करोति। यतोहि ऐकात्म्यानुसन्धानम् एकम्, आत्मनि स्वरूपानुसन्धानम् इति अपरम्। ऐकात्म्यानुसन्धानम् इति चेत् स्वां परञ्च समानरूपेण अनुसन्धानं करोति इत्यर्थः। यथा महाराजेन ऐकात्म्यमेव मन्तव्यं नारायण महेशयोः इत्येवं रूपेण उपपादितम्। ऐकात्म्यम् इति चेत् समानम् इत्यर्थः। समानम् इति चेत् नारायणः एवञ्च शिवः इति अनयोः द्वयोः समानता। तत्किमर्थं भणितम्? शैव वैष्णव कोलाहलादिना परस्परं जनाः निन्दन्तः अधः एव पतेयुः, उद्धारः एव न स्यात् कस्यापि। वैष्णवः शैवं निन्दति, शैवः वैष्णवं निन्दति। परस्पर निन्दायाः सत्त्वात् उभावपि पतितौ भवतः। अतः प्रोक्तम् अनयोः द्वयोः समानत्वमेव भाव्यम्। एवञ्च शैव वैष्णव क्षेत्रेऽपि विद्यमानाः कदापि कोलाहलादिषु प्रवृत्ताः न भवेयुः, स्वतः पतिताः न भवेयुः इति दृष्ट्या भगवता तत्तादृशः एकः उपदेशः कृतः। तदानीं तत्र ऐकात्म्य शब्दप्रयोगः अस्ति। अतः ऐकात्म्यम् इति चेत् समानत्वम् इत्यर्थः। तस्यापि आत्मा एतस्यापि आत्मा इति उभौ एकस्वरूपौ। तदानीम् एषः तु वस्तुतः परमभागवतः परमपुरुषात् परमात्मनः परस्तात् पौत्ररूपेण समुत्पन्नः अम्बुज संभवः
तत्तादृशः अयं तु कथमपि समानः भवितुमेव नार्हति। तथापि लोके विद्यमान रीत्यादिकम् आलोच्य भागवत अपचारादिकं न भवेत्। एवं अन्य देवता निंदादिना पतिताः अपि न भवेयुः इति दृष्ट्या स्पष्टरूपेण तद्वाक्यं भगवता उपदिष्टम्। अत्रापि एकात्मतया अनुसन्धानम् इत्येवं रूपेण भवति चेत् ऐकात्म्यानुसन्धानं जीवस्य ऐकात्म्यानुसन्धानम् इति चेत् जीव समानरूपेण अनुसन्धानम् अथवा परब्रह्म स्वरूप समानरूपेण स्वस्य अनुसन्धानम् इति एकः भावः। द्वितीयः भावः स्वस्य आत्मत्वेन तत्स्वरूपं तु परं स्वरूपं तत्स्वरूपं मदीय आत्मा भवति। नाम कोऽर्थः? मम आत्मा भवति, मयि व्याप्य वितिष्ठते। मयि व्याप्य वितिष्ठन् सन् सः परमात्मा पूर्णपुरुषोत्तमः मां नियमयति। यतोहि आत्मनः तदेव स्वरूपं नियमनकर्तृत्वम्। अतः यदपेक्षितं स्पष्टरूपेण विद्यमानं तत्त्वं तदस्मत्कृते उपदेष्टव्यम्। अतः अत्र एतादृशम् एकं संशयं समुद्घाट्य तत्पूर्वपक्षाभिप्रायमपि उपपाद्य स्वसिद्धान्तमपि स्पष्टं करोति। अत्र तत्रापि कथं विद्यासु विद्यासु इति चेत् उपासनेषु इत्यर्थः। सामान्य उपासनेष्वपि न, परविद्यासु परोपासनेषु नाम 32 ब्रह्मविद्यासु इत्यर्थः। 32 ब्रह्मविद्यासु उपासनं तु परमपुरुषस्यैव परमात्मनः एव परब्रह्म स्वरूपानुसन्धानमेव। अतः परब्रह्म स्वरूपानुसन्धान समये विद्यासु जीवः अयं स्वामपि अवगच्छति। यावत्पर्यन्तम् अहं मां नावगच्छामि तावत्पर्यन्तम् अहं मयि ओतप्रोतं तं परमपुरुषं परमात्मानं नावगन्तुं प्रभवामि। इसलिए तो बोलते हैं कि यह चेद अवेदीन न च सत्यमस्ति न चेदिहावेदीन महती विनष्टिः। यहाँ है इस लोक को ही समझे नहीं तो आगे जाके परलोक का कैसे समझेंगे? यदि अहम मामेव न विजानामि तर्हि मयि विद्यमानं कथम्? अतः मयि परितः विद्यमानं निखिलमपि यावत्पर्यन्तं न जानामि तावत्पर्यन्तं मयि मत्सविदे मत्समूहे मत्समीपे विद्यमानं कथम् अवगन्तुं प्रभवामि? एवञ्च मामेव नावगच्छामि तर्हि मदन्तर्यामिणं परमपुरुषं नहि अवगन्तुं प्रभवामि। अतः स्वात्मानमपि अवगच्छति स्वामपि अवगच्छति स्वात्मानमपि अवगच्छति। स्वात्मनः अवधारणं तदैव शक्यं यदा च स्वां स्वयं अवगच्छति। अतः आत्मतत्वानुसन्धान पुरस्सरमेव परमात्मतत्वानुसन्धानम्। यावत्पर्यन्तं माम् अहं शेषमिति न भावयामि नावगच्छामि तावत्पर्यन्तम् अहं तं परमपुरुषं परमात्मानं शेषिणं नावगन्तुं प्रभवामि। अतः शेषिणः तस्य परमपुरुषस्य परात्परस्य अवगमनार्थं शेषस्य स्वस्य स्वपरितः विद्यमानस्य ओतप्रोतस्य संपूर्णस्य अचेतनात्मकस्य च प्रपञ्चस्य इदमित्थन्त्वेन रूपेण ज्ञानम् अपेक्षितमेव। अतएव तत्त्वत्रयज्ञानम् इत्येवं रूपेणापि तत्त्वपञ्चकज्ञानम् इत्येवं रूपेणापि उपपादनं शास्त्रेषु प्रथितम्। एवं अवगन्तुं प्रवृत्तः
तर्हि परविद्यायां परमात्मनः अनुसन्धानं करोति तर्हि तस्य परस्वरूपस्य अनुसन्धानं जीवस्य एकात्मतया युज्यते अथवा पृथक्तया जीवापेक्षया भिन्नत्वेन रूपेण तस्य स्वरूपस्य अनुसन्धानं कर्तव्यम् अथवा ऐकात्म्य रूपेण कर्तव्यं नाम अहं मां तंच उभयं समान रूपेण अवगच्छामि नाम कोऽर्थः अहमेव आत्मा आत्मा एव अहम् अहं ब्रह्मास्मि इति भावेन अवगन्तव्यम् अनुसन्धेयम् उत मदात्मकत्वेन रूपेण अनुसन्धेयम् इति अद्वैत सम्मत सिद्धान्तः एवञ्च विशिष्टाद्वैत सम्मत सिद्धान्तः इत्यनयोः द्वयोः मध्ये विद्यमान अनुसन्धान भेदम् अस्मत्कृते स्पष्टयितुम् इदम् अधिकरणम् आरभ्य उपपादयति इत्यस्माभिरवगन्तव्यम्। अतएव दर्शयन्ति परविद्यासु सर्वासु जीवस्य एकात्मतया परब्रह्मानुसन्धानम् अथवा पृथक्तया इति संशयः। तत्रैके मन्यन्ते एके शाखिनः एके केचन मन्यन्ते किं मन्यन्ते शरीरे भावात् आत्मनः शरीरे भावात् वर्तमानत्वात् उपासितुः आत्मनः शरीरे एव विद्यमानत्वात् यद् कर्तृत्व भोक्तृत्वापत्तिः अवगम्यते स्वयं कर्ता स्वयं भोक्ता अतः आत्मतया एव अनुसन्धानम् नाम एकात्मतया एव अनुसन्धानम् तदात्मतया अवस्थितस्य परमात्मनस्तु कर्तृत्व भोक्तृत्वादि लक्षण रूप अनुसन्धानं न युज्यते। सचनः कर्ता अयं कर्ता तस्य तु कर्तृत्वं न युज्यते अस्यैव कर्तृत्वं युज्यते। अतः जीवस्य कर्तृत्वादि परिहाराय सर्वासु परविद्यासु एकात्मतया एव परब्रह्मानुसन्धानम्। इदानीं ब्रह्मणः परमपुरुषस्य अनुसन्धानं करोति एकैकस्यामपि विद्यायाम् एकैकः सः जीवः कर्ता भवति इति कथनापेक्षया सर्वत्रापि परब्रह्मैव अनुसन्धानं समानरूपेण भवति। अतः एतस्य कर्तृत्वं मिथ्याकारकं परमपुरुषे एव योजनीयम्। अतः जीवस्य कर्तृत्वादि परिहाराय सर्वासु परविद्या जीवः तु कर्ता न भवत्येव स हि कर्ता परमपुरुषः एव कर्ता। अतः तस्मिन्नेव कर्तृत्वम् अस्माभिः पूर्णरूपेण उपपादनीयम्। अतः सर्वासु परविद्यासु एकात्मतया एव परब्रह्मानुसन्धानं कर्तव्यम्। भिन्नात्मत्वेन रूपेण भिन्न भिन्न रूपेण अनुसन्धानस्य आवश्यकता नास्ति। तर्हि सर्वत्रापि परमात्मानुसन्धानमेव सर्वत्रापि एकात्मतया एव अनुसन्धानम् इत्येवं रूपेण भवति चेत् तर्हि भिन्न भिन्नाः विद्याः इत्येवं रूपेण किमर्थं भवेत् भिन्नं भिन्नम् उपासनं किमर्थं स्यात्। तत्र तत्र विद्यासु भिन्न भिन्न शरीरादीनाम् अवयवादीनां विशेषणानाम् अनुसन्धानं भवत्येव खलु। अतः केवलं परब्रह्मानुसन्धानमेव इत्येवं रूपेण भवति चेत् तदानीं भिन्न विद्यायां भेदः अपि नापेक्षितः भवति। तदानीम् एका एव ब्रह्मविद्या इत्येवं रूपेण स्यात्। तत्रापि द्वयमपि न त्रयमपि न 32 ब्रह्मविद्याः तद्विनापि अन्याः ब्रह्मविद्याः अपि अन्यत्र अन्यत्र वर्तन्ते। अतः स्पष्टयन्ति जीवस्य कर्तृत्वादि परिहाराय सर्वासु परविद्यासु एकात्मतया परब्रह्मानुसन्धानं सर्वत्रापि परब्रह्मैव कर्ता तस्मिन्नेव कर्तृत्वाद्यनुसन्धानमपि
तदानीं तु पूर्णरूपेण सर्वासु विद्यासु एकस्यैव यत् परब्रह्मानुसन्धानं साक्षात् परविद्यासु इत्येवं रूपेण पूर्वपक्षे प्राप्ते सिद्धान्तः उच्यते व्यतिरेकः तद्भावभावित्वात् न तु उपलब्धिवत् व्यतिरेकः तस्मात् भिन्नरूपेणैव पृथक्तया एव अनुसन्धानं सर्वासु ब्रह्मविद्यासु यद्यपि परब्रह्मतत्त्वस्यैव अनुसन्धानं परन्तु प्रथमायां ब्रह्मविद्यायां परब्रह्मानुसन्धानं यत् कृतं तदपेक्षया पृथग्रूपेणैव ब्रह्मविद्यानुसन्धानं दहरविद्यायां भवति। एवं भिन्नभिन्नरूपेणैव अनुसन्धानं कथं भेदः परं ब्रह्म तु एकमेव खलु सत्यं परं ब्रह्म तु एकमेव तत्र सन्देहो नास्ति परन्तु तद्विद्यायाम् अनुसन्धानं यत् कृतं परं ब्रह्म तदपेक्षया अस्यां विद्यायां परब्रह्मानुसन्धानं तदीय विशेषणानाम् अनुसन्धान भेदेन भेदः भवत्येव। एवञ्च तत्र आत्मत्वेन रूपेण अनुसन्धानं क्रियते अत्रापि आत्मत्वेन रूपेण अनुसन्धानं क्रियते तत्र नियमनकर्तृत्वेन रूपेण अनुसन्धानं क्रियते अत्र नियमनकर्तृत्वं न स्यात् अन्तःस्थितिरूपेण अनुसन्धानं क्रियते एवं भिन्न भिन्न अन्तःस्थितिरूपेण केवलं नियमनरूपेण दहरविद्यायां केवलं व्याप्तिरूपेण एवं रूपेण भिन्न भिन्न तदीय स्वरूप अनुसन्धानं क्रियते इति विद्यमानत्वात् यद्यपि जीवात्मनि आत्मत्वेन रूपेणैव अनुसन्धानं तथापि भिन्न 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 ब्रह्मविद्यासु भिन्न भिन्न रूपेणैव परं ब्रह्मतत्त्वस्य अनुसन्धानम् एवञ्च जीवस्य आत्मत्वेन रूपेणैव अनुसन्धानं न तु ऐकात्म्यत्वेन रूपेण अनुसन्धानं समानम् अहं ब्रह्म इति उभयं समानम् इत्येवं रूपेण अनुसन्धानं सर्वथा न भवितुमर्हति। कुत्रचित् दृष्टिविधिरूपेण भवति अतः तत्र दृष्टिविधरूपेणैव अनुसन्धानं भवति अनुसन्धानं तु परमपुरुषस्यैव अन्यथा ब्रह्मविद्या एव न भवति परन्तु तत्र चक्षुरादित्यविद्यायां यत् अक्षिणी अंतर्यामित्वेन रूपेण परमपुरुषस्य अनुसन्धानम् आदित्यविद्यायाम् आदित्ये अंतर्यामि रूपेण अंतस्थितिरूपेण स्व आपरनखात् सर्व एव सुवर्णः इत्यादि रूपेण परमपुरुषस्य तादृशस्य अनुसन्धानम् इत्येवं रूपेण तत्तादृशः भेदः इत्याकारकः एकविद्यातः अपरविद्यायाम् अनुसन्धाने भेदः अस्ति एवञ्च जीवः अपि स्वस्य आत्मत्वेन रूपेण अनुसन्धानमेव करोति न तु स्वां तञ्च अभिन्नरूपेण अनुसन्धानं कर्तुमर्हति इत्यर्थः इति। अतः व्यतिरेकः एव कथं तद्भावभावित्वात् यत्कर्तृरूपस्य रूप अन्नस्य उपासितुः एकात्मतया परमात्मा अनुसन्धेयः उपासितुः आत्मतया एव परमात्मा अनुसन्धेयः उपासितुः आत्मतया इत्येवं रूपेण उच्यते चेत् तदानीम् उपासितुः आत्मरूपेण विद्यमानः सः परमपुरुषः परमपुरुषः आत्मतया इत्येवं रूपेण वदति। एवं किन्तु कर्तृत्वादि परिहाणाय अपि उपास्यतया भिन्नः अनुसन्धेयः एषः कर्ता भवति परमपुरुषः एव कर्ता न तु जीवः कर्ता अहं यदि उपासनं करोमि रूपेणैव सः परमपुरुषः अनुसन्धाने विषयो भवति यदि भवान् अनुसन्धानं करोति तदानीं त्वत्कृते त्वदीयकार्येषु
त्वदीय उपासन कार्ये अपि कर्तृत्वेन रूपेण भगवान् अनुसंधान विषयो भवति। अतः तत्तदात्मनि तत्तत्कर्तृत्वम् एवं न केवलं तावदेव स्वस्मिन् कर्तृत्वं नास्ति इत्यपि भाव्यम्। मयि परमपुरुषस्य अनुसंधानम् अहं करोमि, तदानीं मयि मां मत् परमपुरुषं मत्कर्तृत्वेन रूपेण नाम अहं यत् करोमि तत् सर्वत्रापि स एव कर्ता। केवलं कार्यमेव इति न, उपासनात्मककार्यमपि एकं कार्यं खलु, तत्रापि तादृश उपासनकर्तृत्वमपि तस्मिन्नेव योजयामि। अहं कुत्र करोमि, सः करोति इत्येवं रूपेणैव अहं करोमि। अतः कार्येषु कदाचित् अहं मदीयकर्तृत्वभावं कथमपि त्यक्तुं शक्नोमि। कार्येषु इति चेत् लौकिकव्यापारेषु, परन्तु उपासनकार्ये स्वस्य कर्तृत्वत्यागः अस्ति खलु, सः अत्यधिकः कठिनतमः। बोलते भी हैं हम, बाहर का बाकी काम तो कोई भी कर सकते हैं, हाँ तो मैनेज करवू पड़से ना, मैनेज करवू पड़से इत्येवं रूपेणापि भाव्य यावत् दिनपर्यन्तम् अहम् उपासनं करोमि, अनुसन्धानं करोमि, पूजादिकं करोमि, आराधनादिकं करोमि, वो मैं ही किया हूँ इत्येवं रूपेण मय्येव आरोपणं करोमि। तत् परमपुरुषे अर्पयितुं प्रवृत्तः एव न भवामि। यदि अर्पयितुं प्रवृत्तो भवामि तदानीमेव खलु मयि सः भावः आयाति। सः करोति, सः कारयति, तद्वा तदेव मदीयं, स एव मदीयकर्ता, अहं तु न कर्ता। अतः उपनिषद्वाक्यस्यापि स एव अर्थः, नाहं कर्ता स हि कर्ता। उपासनात्मककार्येऽपि अनुसन्धानेऽपि तीर्थयात्रादिष्वपि परमपुरुषस्य दिव्यमङ्गलविग्रहस्य सेवादिष्वपि सर्वत्रापि अनुसन्ध साक्षात् उपविश्य बहुकालपर्यन्तं यत् ब्रह्म अनुसन्धानं करोमि, उपासनम् इत्याकारकं, तत्रापि कर्तृत्वं तस्मिन्नेव। तस्मिन् कर्तृत्वं वक्तव्यं, स्वस्मिन् कर्तृत्व परिहाणं कर्तव्यं। नाम नाशः भवेत्, समूल विनाशः परिहाणम् इत्यस्य। सामान्य विनाशः नास्ति, परिहाणं नाम समूल विनाशः भवेत्। मयि कथमपि कर्तृत्वानुसन्धानम् ईषदपि न भवेत्। मयि नहीं किया होता तो ये कैसे हो सकता इति कथमपि भावादिकं समायाति। अतः तत् कथमपि न भवेत् इति कृत्वा तावत्पर्यन्तम् अनुसन्धानं कर्तृत्वादि परिहाणाय अपि उपास्यतया यावत्पर्यन्तम् अहं तेन सह ऐकात्म्यम् अनुसन्धानं करोमि, तदानीं कर्तृत्व अनुसन्धानं मय्येव तिष्ठति, क्योंकि मयि और वो दोनों समान है। यदि कर्तृत्व प्रहाण पर्यन्तं गन्तव्यं, कर्तृत्व अनुसन्धानं तस्मिन्नेव वक्तव्यं, न मयि, तदानीं तु पृथक्तया एव अनुसन्धानं योग्यम्। यदि स्वरूपानुसन्धानम् एकरीत्या भवति तदानीं तु एतादृशम् अनुसन्धानं न भवितुमर्हति। अतः स्पष्टयन्ति भाष्यकाराः भाष्ये, कर्तृत्वादि परिहाणाय अपि उपास्यतया परब्रह्म स्वरूपं यद्वर्तते तत् भिन्नः इत्येव अनुसन्धेयः, भिन्नरूपेणैव अनुसन्धानं कर्तव्यम्। एवं एकस्यां विद्यायां यद् उपासनं कृतं तदपेक्षया भिन्नरूपेणैव उपासनम् अन्यस्यां विद्यायां कर्तव्यम्। नाम एकत्र कर्तृत्वानुसन्धानं क्रियते, अपरत्र कर्तृत्व प्रहाण अनुसन्धानं क्रियते, एकत्र अंतर्यामी रूपेण अनुसन्धानं करोति, अपरत्र दृष्टि कर्तृत्वेन रूपेण दृष्टिविधान रूपेण अनुसन्धानं करोति। एवं भिन्न भिन्न रीत्या एव तत्र पृथक्त्वानुसन्धानमेव योग्यम्। कथम् इतोपि स्पष्टयति, किञ्च
सांसारिक स्वभावात् मुक्ते अपहत पापमत्वादि प्राप्त्यर्हे शुद्ध निजात्मनि। निज आत्मा स्वात्मा इत्यर्थः। स्वात्मा शुद्धः भवति कदा? यदा मुक्तः तदा। मुक्तः इति चेत् कदा? यदा विरजां तीर्त्वा गच्छति तदा। विरजाम् उत्तीर्य गच्छति इति चेत् तदानीं किं भवति? सूक्ष्म शरीरमपि अपगच्छति, स्वयं स्वस्वरूप अनुसंधाने भवति। अपहत पाप्मा विजरो विमृत्युर्विशोको विजिगत्सो अपिपासो अपिपासो सत्यकामः सत्यसंकल्पः इत्याद्युक्तरीत्या गुणाष्टक विशिष्टः भवति। यद्गुणाष्टक वैशिष्ट्यं परमपुरुषे परमात्मनि उपासनादिषु अनुसंधानं कृतं तत्तादृशस्वरूपं स्वस्मिन् भवति। नाम यथा परमपुरुषः शुद्धः तथा एषोऽपि परमशुद्धः भवति। पूर्णरूपेण सत्त्वगुण परिपूर्णो भवति। सः परमात्मा अनयोर्मध्ये एक एव भेदः। सः सत्त्वपरिपूर्णः एव आसीत्, एषः सत्त्वपरिपूर्णः अभवत् इदानीं विरजां तीर्त्वा। अतः एतावानेव भेदः। अतः वदति स्पष्टरूपेण संसारसम्बन्धे यत्र नासीत् सांसारिकसम्बन्धात् जगत्सम्बन्धात् योऽयं मुक्तः मुक्त्यनन्तरं मुक्ते तस्य अपहतपाप्मत्वादि अर्हः एषः शुद्धनिजात्मा भवति। शुद्धे निजात्मनि यो व्यतिरेकः यो भेदः भिन्नः भेदः कस्मात् भेदः? परमपुरुषात् भेदः, प्रपञ्चात् भेदः। एकस्मात् आत्मनः अपरः आत्मा यो वर्तते जीवः तस्मादपि भेदः। अतः जीवेष्वपि भेदः, जीव अचेतनेष्वपि भेदः, चेतना अचेतनयोः भेदः, चेतना अचेतनयोः परमपुरुषेण सह भेदः इति पूर्णरूपेण भेदः, व्यतिरेकः। ततः पृथक्तया स्थितः एवं गुणाष्टक विशिष्टो भवति। तथापि परमात्मा अपेक्षया एषः पृथक्त्वेन रूपेण इव स्थितः। गुणे समानता, परन्तु सः एषः संसारान् मुक्तो भूत्वा तत्स्वरूपं प्राप्तवान्। सः तु स्वभावतः एव तत्स्वरूपेण वर्तते। एवं पृथक्त्वेन स्थितः एषः जीवः अपहतपाप्मत्वादि परमात्मगुणकलापः। यद् स्वस्य अनुसन्धानं करोति, परन्तु अपहतपाप्मत्वादि गुणविशिष्टरूपेण अनुसन्धानं करोति। एते गुणाः अपहतपाप्मत्वादयः परमपुरुषस्य स्वभावसिद्धाः गुणाः। अतः स्पष्टयन्ति अपहतपाप्मत्वादि परमात्मगुणकलापः समूहः इत्यर्थः। परमात्मनगुणकलापः यः वर्तते सः अनुसन्धेयः। तत्तादृशः गुणः एव स्वस्मिन् येषः साक्षात्करोति, अवगच्छति। नाम स्वस्वरूपविशिष्टः भवति। नाम यदा संसारबन्धे प्रवृत्तः तत्पूर्वं यथा एषः आसीत् तद्वदेव अभवत् मुक्त्यवस्थायाम् इत्यर्थः। यद् सः अनुसन्धेयः कुतः? तद्भावभावित्वात्। परमात्मा तद्भावः नाम परमपुरुषस्य सम्बन्धित्वेन रूपेण भावस्य भावः भवति। परमपुरुषस्य सेवकभावः भवति। परमपुरुषस्य पार्षदभावः एतस्य कृते भवति। यदि पृथक्त्वस्य अनुसन्धानं न भवति तर्हि पार्षदभावेन सेवां कथं करोति? दृष्टान्तार्थं
अर्चकः अर्चकस्तु हरिः साक्षात् इत्यस्ति। अर्चकः मन्दिरे गत्वा मन्दिरे स्थित्वा अहम् एवञ्च भगवान् उभवपि समानौ इति भावनां करोति चेत् सः सेवको भूत्वा परमपुरुषस्य परमात्मनः सेवामेव कर्तुं न शक्नोति। और ये भी हो जाएगा कि मुझे ही पूजा कीजिए। ये और भी अच्छी तरह से समझना है। तो गुरु के पास चेला, सदगुरु के पास सेवक, साधुराम, सह यदि स्वयं स्वाम तत्समानमेव भावयति, मैं भी कल ना परसों सदगुरु तो हो ही जाऊंगा ना, अत्यारथ थई जाऊं, शू वांधो छे। तदानीं सद्गुरु सेवां कर्तुं न प्रभवति एषः। नाम कोऽर्थः पार्षद भावः नायाति यावत् पर्यन्तं पृथक् भावः नास्ति। यदि अहं सह समानः इति भवति तदानीं पार्षद भावो न भवति। यदि अहं सह समानः न, तस्मादहं भिन्नः, तस्मादहम् अवरः, यतोहि तस्मिन् स्वभावतः एव अपहतपापत्वादयः आसन्। मयि तत्कृपया अपहतपापत्वादयः इदानीं मुक्त्यवस्थायां जागृताः। तदानीमेव सः तत्सेवां कर्तुं प्रभवति। जागृतत्वात् यावान् गुणजागरणम् अभवत् तावत् सत्वरूपां सेवां कर्तुं प्रभवति। हम इसलिए बोलते हैं कई मंदिरों में अथवा कई साधु सद्गुरु का सेवा करता है तो અત્યાર સુધી ભાવ જાગ્યું નથી એટલા માટે કરી નહીં શકાય। આ કરે છે પરંતુ પૂર્ણ રીતે નહીં। તદાनीं भाव जागरणं यावत् पर्यन्तं न भवति तावत् पर्यन्तं कर्तुं न प्रभवति। इसलिए बोलते हैं सद्गुरुओं का अथवा अपना गुरुओं का, आचार्यों का अपना भाव से देखना ही नहीं है। यद्यपि तत्स्वरूपेणैव भवन्ति अस्मत्सदृशाः एव मांसशोणितादि विशिष्टाः, तथापि अस्मदपेक्षया ते सर्वथा पराः। अस्मदपेक्षया दिव्य विग्रहः परमपुरुषवद् दिव्य विग्रहो न स्यात्, परन्तु अस्मदपेक्षया तु दिव्यता अस्त्येव। तां दिव्यतां ज्येष्ठे तस्मिन् सद्गुरौ आचार्ये अवलोकयति चेदेव येषः पार्षदो भवितुमर्हति, सेवको भवितुमर्हति, सेवां कर्तुं प्रभवति, अन्यथा तु न। लोक में भी इसलिए आ गया पति पत्नी सब समान है ऐसा बोलने लगे, इसी कारण से घर में कौन काम करने वाला है ऐसी स्थिति में आ गया। गुरु शिष्य सब समान है इसलिए कौन पढ़ाएगा कौन सुनेगा ये भी चला गया। कदाचित छात्राः एव ज्येष्ठाः भवन्ति, आचार्याः तदनुगुणाः भवन्ति। आपको कब चाहिए तब आइए पढ़ाएंगे, हम जब पढ़ाएंगे तब आप आइए, इसी स्थिति चला गया। नाम समान अनुसंधानम् आगतं खलु तत् कुत्रचित् एतादृशं क्लेशम् आतनोति। अतः अहं ब्रह्मास्मि भावेन अनुसंधानं सर्वथा शक्यमेव न भवति। अतः ऐकात्म्यानुसंधानं न, अपि तु परतत्त्वस्य स्वात्मतया अनुसंधानं कर्तव्यम्। अतः तदेव स्पष्ट इति। अतः ब्रह्मविद्यास्वपि सर्वत्र भिन्न भिन्न विद्यासु भिन्न भिन्न रीत्या एव परमपुरुषस्य परमात्मनः तत्स्वरूपस्य अनुसंधानं एषः जीवः पृथक्तया एव करोति। पार्थक्यं नास्ति चेत्, भेदो नास्ति चेत् पार्षद भावः नायाति, सेवां न करोति, सेवा मुक्तिं च नाधिगच्छति, अत्रैव पुनः परिवृतो भवति। अतः स्पष्टयन्ति अपहतपाप्मत्वादि आत्मगुणकलापः सोऽनुसन्धेयः कुतः तद्भावभावित्वात् परमात्म पार्षदत्व उपलब्ध्या
परमात्म भाव भावित्वात् न तो उपलब्धिवत। ये परमात्मा स्थान का उपलब्ध कर लिया, प्राप्त कर लिया, इस दृष्टि से होगा तो ऐकात्म्य भावानुसंधानं भवति, तदानीं पार्षदत्वोपलब्धिः न भवति इत्यर्थः। न तो उपलब्धिवत् यथा जीवात्मनः कृष्णोपासनेन स्वविषया स्वस्वरूपोपलब्धिः। जीवात्मा एषः कृष्णस्य तस्य परमपुरुषस्य उपासनं करोति, तदानीं तु स्वस्वरूप उपलब्धिर्भवति। अपहतपात्मत्वादि उपलब्धिः एव स्वस्वरूपोपलब्धिः, तद् उपलब्धिं प्राप्नोति। तथा अपहतपात्मत्वादि गुणोपलब्धिः परमात्मोपस उपासनेन स्वविषया न भवति। परमात्मोपासनम् अभूत् इति कृत्वा परमात्मनः अपहतपात्मत्वादिकमेव अत्र अस्ति, एवञ्च तत्समानमेतदभूत्, तद्विषयमभूत् इत्येवं रूपेण नास्ति। किन्तु तदुपासनेनैव परमात्मविषया तद्गुणलब्धिः, तदुपासनेनैव परमात्मविषया तद्गुणलब्धिः। केवलं परमपुरुषस्य तस्य उपासनेनैव तदीयाः गुणाः अपहतपात्मत्वादयः अनेन उपलब्धाः भवन्ति, प्राप्ताः भवन्ति इत्यर्थः। जीवस्य परमात्मोप उपासनेन अपहतपात्मत्वाद्यष्टगुणोपलब्धि कथने विरज विमृत्युत्वयोः वस्तुतया जीवस्वरूपे विद्यमानत्वात् कथं पुनः तत्र एतदपि पृच्छन्ति। अपहतपात्मत्वादिकं तु अस्ति, विरजत्वं विमृत्युत्वम् इत्याकारकं यद्वर्तते तत्तु स्वरूपेणैव वर्तते। विगतः रजः यस्मात् सः विरजः, विगतः मृत्युः यस्मात् सः विमृत्युः, तन्नास्ति नित्यः भवद्येषः। यत् विरजत्वं रजोरहितत्वं, विजरत्वं, विजरत्वं जरारहितत्वं, तदपि एतस्य कृते नास्त्येव। स्वभावसहजमेव खलु एतस्य कृते। जरा तु शरीरस्य पाञ्चभौतिकस्य, मृत्युः शरीरस्य पाञ्चभौतिकस्य। अतः स्वभावतः एव विजरत्वं विमृत्युत्वं तु अस्त्येव खलु जीवस्य कृतेपि। यथा तत्कृते अभवत् तथा इति कदाचित् एषः प्रश्नः अपि भवेत्। अतः स्पष्टयन्ति विजरत्व विमृत्वत्वयोः वस्तुतया जीवस्वरूपे विद्यमानत्वात् कथं पुनः परमात्मतस्तत्प्रादुर्भावः। विजरत्व विमृत्युत्वं तु परमात्मतः कथं लब्धं? विजरत्वं विमृत्युत्वं तु स्वभावतः एव आसीत् खलु। अग्रे यदुक्तम् अन्यत् सर्वं तत्तु अङ्गीकुर्मः। अपहतपात्मत्वं इत्यादिकं तु गुणाष्टकविशिष्टे गुणाष्टकमध्ये षड्गुणाः तस्मादागताः, अन्यद्वयं तु एतस्मिन्नेव आसीत् खलु इत्येवं रूपेण कदाचित् भावना भवेत्। अतः स्पष्टयन्ति इति चेत् तत्रोत्तरम् अनाद्यविद्यासम्बन्धबलेन जीवस्य अनादिजन्म जन्म मरणादि प्रवाह प्राप्तौ जरामरणादि धर्मोपलब्धेः नित्य विद्यमानत्वात् जीवः एषः एतस्य कृते अविद्यासम्बन्धेन जरादयः प्राप्ताः। सा च अविद्या अनाद्य विद्या इदानीम् इत्येवं रूपेण उपलब्धा अनन्तरं गच्छति इति तु नास्ति। अनाद्य विद्या सम्बन्धेन एतस्य कृते जन्म जरामरण प्रवाहः वर्तते। तत्तादृश जन्म जरामरण प्रवाहस्य अपगतिः परमपुरुषस्य परस्तात् भवति। नाम कोऽर्थः? एतस्य कृते जरा नास्ति, एतस्य कृते मृत्युर्नास्ति, तथापि अनाद्य विद्या सम्बन्धेन चक्रवत् अनवरतं प्राप्त जरामरण सम्बन्धः अस्ति खलु। तादृश सम्बन्धः एव अपगच्छति। नाम कोऽर्थः? तच्चक्रात् बहिर्भवति इत्यर्थः। नाम जरामरण चक्रात् बहिर्भवति। जरामरण चक्रस्य प्राप्तिः एतस्य कृते अनाद्य विद्या सम्बन्धेन वर्तते।
जरामरण चक्रस्य ईषदपि प्राप्तिः परमपुरुषस्य कृते नास्त्येव स्वभावतः एव जरामरण चक्रात् विगतः सः एषः तु तच्चक्रे वर्तते खलु तस्मात् बहिरायाति तत् परमात्मनः परस्तात् भवति नाम चक्रात् बहिर्भूतत्वं परमपुरुषस्य अनुग्रहात् संभवति इत्यर्थः अतः स्वभावतः अस्ति तत्कृते तथापि तच्चक्रे पतितः चक्रात् बहिरायाति चेदेव खलु तच्चक्रात् बहिरागमनं परमपुरुषस्य संगात् परमपुरुषस्य उपासनात् परमपुरुषस्य स्वीय दिव्य मंगल विग्रह साक्षात्कारं यदि स्वयं कारयति तदानीमेव एतस्य कृते भवति अतः तत्प्रवाह प्राप्तौ जरामरणादिधर्मोपलब्धेः नित्य विद्यमानत्वात् नित्यं यदस्य कृते तदस्ति अतः तद्वस्तुतस्तु तौ परमात्मधर्मावेव अतः सः अपि परमात्मधर्मावेव परमात्मधर्मः परमात्मनः उपासनादेव भवति यावत्पर्यन्तं परमात्मनि विजरत्वं विमर्त्युत्वस्य अनुसन्धानम् एषः स्पष्टरूपेण तच्चक्रात् बहिर्भूतत्वेन रूपेण तं नानुसन्धत्ते तावत्पर्यन्तम् एतस्मिन् ते गुणाः नायान्ति नाम कोऽर्थः एषः तत्तादृशं स्तरं नाधिरोहति इत्यर्थः अतः न तु एषः जीवधर्मौ एषः जीवस्य स्वरूपावगतः धर्मः नास्ति परमपुरुषस्यैव धर्मः अतः न तत्र शङ्कावकाशः अतः गुणाष्टकम् इत्यद्वर्तते तत्र गुणाष्टकम् अष्टौ गुणाः अपि परमपुरुषस्य अनुसन्धानादेव तदीय कृपाविशेषादेव एषः प्राप्नोति अतः पृथक्तया एव अनुसन्धानं ब्रह्मविद्यास्वपि सर्वत्र पृथक्तरूपेणैव अनुसन्धानं कर्तव्यं स्वस्मिन्नपि परमपुरुषस्य अनुसन्धानं स्वापेक्षया भिन्नत्वेन रूपेणैव अनुसन्धानं विधेयम् अतः न शङ्कावकाशः अतः उपासकेन सर्वपरविद्यासु सर्वत्रापि अपहतपात्मत्वादि गुणानुसन्धानेन सर्वात्मा परमात्मा सर्वेषाञ्च समेषां चेतनाचेतनानाञ्च सर्वेषाञ्च आत्मा अयं परमात्मा स्वापेक्षया एतेभ्यः अचेतनेभ्यः अपि प्रपञ्चगतेभ्यः वस्तुभ्यः भिन्नरूपेणैव अनुसन्धेयः एषः सर्वात्मा इत्येवं रूपेण अनुसन्धेयः एकात्मा ऐकात्म्यरूपेण अनुसन्धानं न कार्यम् इति तात्पर्यम् इति एक आत्मन शरीरे भावात् व्यतिरेकः तद्भावभावित्वान्न तूपलब्धिवत् इति सूत्रद्वयात्मकम् इदं शरीरे भावाधिकरणं संपूर्णम् अग्रे अंगावबद्धाधिकरणं तत् अग्रिमे वर्गे आलोकयामः। जय श्री स्वामीनारायण। जय श्री स्वामीनारायण।